श्री दुर्गा सप्तशती अंतर्गत माताजीनो बीजो अध्याय छे। प्रेमपूर्वक भावपूर्वक मामा चित्त लगाड़ी अने भणिए। अथ द्वितीयोऽध्यायः अथ विनियोगः। ॐ मध्यम चरित्रस्य विष्णुर्षिः महालक्ष्मीर्देवता उष्णिच्छन्दः शाकम्भरिशक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मीप्रीत्यर्थं मध्यम चरित्र जपे पाठे विनियोगः। अथ ध्यानम् अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसीं च चर्म जलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्ते प्रसन्नानां सेवे शैरिवमर्दिनीमिहमहा लक्ष्मीं सरोजस्थिताम्। ॐ रिं ऋषिर्वाच देवासुरमवद्युद्धं पूर्णमब्दशतं पुरा महिषेऽसुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितम् चित्वाच सकलान् देवा निन्द्रो भून्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथावृतं तयोस्तद्वन्महिषासुरचेष्टितम् त्रिदिशः कथयामासुर् देवाभिभवविस्तर सूर्येन्द्राग्ननिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवादितिष्ठते स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथामर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्व मम रारे विचेष्टितम् शरणं वः प्रपन्नास्मो वदस्तस्य विचिन्त्यता इत्थं निशम्य देवानां वचांसि मधुसूदनः चकार कोपं सम्भुश्च भृगुनिकटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्रमहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत अतीव तेजसा कूटं ज्वलन्तामिव पर्वतम् ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्धर अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्तं तदभुन्नारि व्याप्तलोकत्रयं द्विषा यदबुच्छाम्बवं तेजस्तेना जायत तन्मुखम् याम्येन च भवन् केशा बाहवो विष्णु तेजसा सौम्येन स्तनयुग्मं मध्यं चेन्द्रेण च अभवत् वारुणेन च जंघोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्या कौबेरेण च नासिका तस्यासुदन्ताः सम्भूता प्राजापत्येन तेजसा नयनत्रिणयं जगजे तथा पावक तेजसा प्रोच सन्ध्यस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजो राशे समुद्भवाम् तां विलोक्य मुदं प्रापु रमरामैषार्दितः शूलं शूलाद्विनिष्कृष्य ददौ तस्य पिनाकधृक् चक्रं च दत्त्वा कृष्णः समुत्पाद्य स चक्रतः शङ्खं च वरुणशक्तिं ददौ तस्य हुताशनः मारुतो दत्तवान् चापम् बाणपूर्णे तथेषुधि वज्रमिन्द्रसमुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो
घण्टामैरावताद्गजा कालदण्डाद्यमो दण्डम् पाशं चाम्बूपतिर्ददौ प्रजापतिश्चाक्षमाला ददौ ब्रह्मा कमण्डलो समस्तरोमकूपेषु निजरस्मिन् दिवाकरः कालश्च दत्तवान् खड्गम् तस्याश्च चर्म च निर्मल शिरोदश्चामलं हार मजरे च तथाम्बरे चूडामणिं तथा दिव्यम् कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरो विमलौ तद्वद् ग्रेवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मल अस्त्राण्यनेकरूपाणि तथा भेद्यञ्च दंशनम् अमलान पङ्कजमाला शिरस्यूरसि चापरा अददज्जलदस्तस्यै पङ्कजं चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणिभूषितम् नागहारं ददौ तस्यै धत्तेयः पृथिवीमिमाम् अन्यैरपि सुरदेवी भूषणैरायुधैस्तथा सम्मानितानादोच्चैः साट्टहासं मुहुर्मुहुः तस्या नादेन घोरेण कृष्णमापुरितन्नवः अमायताति महता प्रतिशब्दो महानभूत् चुक्षुः सकला लोका समुद्राश्च च कम्पिरे चचालवसुधा चेलुः सकलाश्च महीधराः जयति देवाश्च मुदा तामूचुः शिववाहिनी तुष्टवरमुनयश्चैनाम् भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यमरारयः सन्नद्धाखिलसैन्यास्ते समुतस्थोरुदायुधाः महिषासुरः अभ्यधावत्तं शब्द मशेषेरसुरवृतः सदर्शा ततो देवे व्याप्तलोकत्रयं द्विषा पादाक्रान्तानरतुं किरीटोल्लिखिताम्बरां शोभिताशेषपातालं धनुर्ज्यानिस्वनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थिताम् ततः प्रवर्तते युद्धं तया दिव्यासुरद्विषा शस्त्रास्त्रैर्बहुधा मुक्ते रादिपीतदिगन्धरम् महिषासुरसेनानि चिक्षुराख्यो महासुरः यूदे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुधे षड्भिर्नृतग्राख्यो महासुरः अयुध्यतायुतानाञ्च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुते रसिरोमा महासुरः अयूतानां शते षड्भिर्बाष्कलो युधैरणे गजबाजे सहस्रोघे रणेके परिवारितः ऋतोरथानां कोट्या च युद्धे तस्मिन् अयुध्य च विटालाख्यो युतानाञ्च पञ्चाशद्भिरथायुधैः युधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्र युतसो यूदे संयुगे दिव्या सह तत्र महासुराः कोटिकोटि सहस्रेषु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्रापुन्महिषासुरः ओमरेभिन्निपालैश्च शक्तिर्भिर्मुसलैस्तदा यूदो संयुगे दिव्या खड्गे परशुपट्टिषैः केचिच्चिक्षुः शक्ति केचित् पाशास्तथा परे देवीं खड्गप्रहारेस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि स्वस्त्राणि चण्डिका लील एव प्रतिच्छेज निजशस्त्रास्त्रवर्षिणे अनायस्तानना देवी सूयमाना सुरर्षिभिः मुमोचा सुरदेहेषु शस्त्राण्यस्यान् चेश्वरे सोऽपि कृतो दुतशतो देव्या वाहन केसरे चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासां मुमुचेयांश्च युध्यमाना रण्यम्बिका त एव सद्य सम्भूता गणा शतसहस्रशः युधुस्ते परशुभिर्भिन्दिपालासि पट्टिषैः नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः आदयन्द्रपटहान् गणः संखास्तथा परे मृदङ्गांश्च तथैवाण्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन
गदयासक्तिवृष्टिभिः खड्गा दिविश्च शतशो निजगान महासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहिता असुरान् भूय पाशेन बद्ध्वा चान्यान् कर्षयत् केचिद्विदा कृतास्तीक्ष्णे खड्गपातैस्तथा परे विपोतिता निपातेन गदया भुवि शेरते मुशलेन वृषं हतः केचिन्निपतता भूमौ भिन्ना शूलेन वक्षसे निरन्तरः सरोगेण कृता केचिद्रणाधिरे सेनानुकारण प्राणान् मुमुचु स्त्रिदशार्दनाः केशाचित् बाह्व छिन्ना छिन्न ग्रीवास्तथा परे शिरांसे पेतुरन्येषां मन्ये मध्ये विदारिताः विच्छिन्ना जङ्घास्त्व परे पेतुरव्या महासुराः एकबाह्वक्षचरणाः केचिद् दिव्याद्विदक्ताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः अबन्धायुधुर्देव्या गृहीत परमायुधाः नन्द्रुतुश्चापरे तत्र युद्धे तुर्यलयाश्रिताः कबन्धाच्छिन्न शिरसः खड्ग सकृष्टिपाणयः तिष्ठ तिष्ठेति भासन्तो देवी मन्ये महासुराः पातिते रथनागाश्वे रसुरेश्च वसुन्धरा अवज्ञासा भवत्तत्र यत्राभूत्समहारणः शोणितोघा महानद्यः सद्यस्तत्र प्रसुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्य मसुराणां तथाम्बिका निन्ये क्षयं यथा वाणि तृणदारु महाजया स च सिंहो महानाद मुत्सृजन्दुतकेसरः शरीरेभ्यो मरारीणा मसूनिव विचित्वते देव्या गणेश्च तेस्तत्र कृतं युद्धं महासुरे यथेषां तुतुसुरदेवः पुष्पवृष्टिमुचोदिवे श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये द्वितीयो जगदम्बार्पणमस्तु। माँ करुणामयीनी कृपार्थे त्रिजा अध्यायनो पाठ करिए। ओम नमश्चण्डिकायै अथ तृतीयोऽध्यायः अथ ध्यानम् उद्यद्भानुसहस्रकान्तिमरुणा क्षोमं शिरोमालिका रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसत् भक्तारविन्दश्रियं देवीं बद्धहिमांसुरत्नमुकुटां वन्देरविन्दस्थिता। ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानिश्चिक्षुरः कोपाद्यो युद्धोमथाम्बिका स देवीं सर्ववर्षेण ववर्ष समरेश्वरः यथा मेरुये शृङ्गं तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलैव सरोत्करान् जगान तुरगान् बाणे यन्तारं चैव वाजिना चिच्छेद च धनुसद्यो ध्वजं चाति समुच्छ्रितम् विव्याध चैव गात्रेषु छिन्न धन्वानमाशुकैः सच्छिन्न धन्वा विरथो हताशुवत सारथिः अभ्यधावत तां देवीं खड्गचरमधरो सुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजगान भुजे सव्ये देवीमप्यति वेगवान् तस्या खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राह शूलंस कोपादरुणलोचनः शिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभि रविबिम्बमिवाम्बरात् दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तच्छूलं सतदातेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमुपतौ आजगाम गजारूढः चामरस्त्रिशार्दनः सोऽपि शक्तिं ममोचाथ देव्यास्तामम्बिकादृतम् ओङ्काराभिहतां भूमौ पातयामास निष्प्रभा भग्नां शक्तिं निपतितां
दृष्ट्वा क्रोध समन्वितः चिक्षेप चामरशूलं बाणेस्तदपि साक्षिणः ततः सिंहः समुत्पत्य गजगुम्भान्तरे स्थितः बाहुयुद्धेन युधे युद्यमानौ ततस्तौ तु तस्मान् नागान् महिं गतौ युद्धादेति संग्रब्धौ प्रहारैरति दारुणैः ततो वेगात् खमुत्पत्य निपत्य च मृगारिणा परप्रहारेण शिरश्चामरस्य पृथक् कृतः उदग्रश्चरणे देव्या शीला वृक्षादिभिर्हतः दन्तमुष्टिस्थलैश्चैव परालश्च निपातितः देवी क्रुद्धा गदापातेश्चूर्णयामाश्चोद्धतम् भाष्कलं बिन्दिपालेन बाणेस्ताम्रं तथान्तकम् उग्राश्च मुग्रवीर्यं च तथैव च महाहनुम् त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरी विडालस्यासिनाकायात् पातयामाश वै शिरः दुर्धरं दुर्मुखं चोभौ एवं संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान्गणान् कांश्चित्तुण्डप्रहारेण खुरक्षेपेस्तथा परान् लाङ्गूलताडिताश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन काश्चिद्दपरान् नादेन भ्रमणेन च निःश्वासापवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकमप्यधावत सोऽसुरः सिंहं हन्तुं महादेव्या कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः पुरखुणामहीतलः शृङ्गाभ्यां पर्वतानुच्च चिक्षेप च ननाद च वेगभ्रमणविक्षुर्णा महीतस्य विशीर्यत लाङ्गूलेन हतश्चाब्दे प्लावयामास सर्वतः धुतशृङ्गा विभिन्नाश्च खण्डं खण्डं युर्घनाः श्वासा निलसतः सतसो निपेतुर्नभसोचनः इति क्रोध समाद्मात् मापतन्तं महासुरं दृष्ट्वा सा चन्द्रिका कोपं तद्वधाय तदाकरो साक्षिप्त्वा तस्य वैपाशं तं बबन्द महासुरं प्रत्याज माहि संरूपम् सोऽपि बद्धो महामृधे ततः सिंहो भवत् सद्यो यावत् तस्याम्बिका शिरः तावत् पुरुषः खड्गपाणिरदृश्यया तत एवाशु पुरुषं देवी चिच्छेदशायिकैः खड्गचर्मणा सार्धं ततः सोऽभुन्महागजः करेण च महासिंहं तं चकर्ष जगर्ज च करं देवी खड्गेन निरकृनतः ततो महासुरो भूयो माहिषं वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचर ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमाम् पपौ पुनः पुनश्चैव जहासारुणलोचना ननर्द चासुरसोऽपि बलवीर्यमदुद्धतः ईशानाभ्यां च चिक्षेप चण्डिकां प्रति भूधरा सा च तान् प्रहितांस्तेन चूर्णयन्ते शरत्करेः उवाच तमदौ दूत मुखरागाकुलाक्षर देव्युवाच गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहम् मया त्वयि हरित्रैव गर्जिष्यन्त्यासु देवता ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारुढातं महासुरं पादेनाक्रम्य कण्ठे च सूरेणैनवताडया ततः सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासो युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः ततो हाहा कृतं सर्वं दैत्यसैन्यं ननाशत प्रहर्षं च परं जग्मो सकला देवता गणाः दुष्टवस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः गन्धर्वपतयो नन्दृतश्चरो गणः जय जय श्री मार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवि महात्म्ये तृतीयः जगदम्बार्पणमस्तु। दुर्गा सप्तशती अंतर्गत देवताओं द्वारा जे स्तुति थई छे जे सक्रादेय नामे प्रचलित छे ए चतुर्थो अध्याय
માતાજીનો પ્રારંભ કરીએ. કાલાભ્રાભાં કટાક્ષૈરરિકુલભેદાં મૌલિબદ્ધેન્દુરેખાં શંખં ચક્રં કૃપાણં ત્રિશિખમપિ કરેરુદ્વહંતીં ત્રિનેત્રાં સિંહસ્કંધાદિરૂઢાં ત્રિભુવનમખિલં તેજસા પૂરયંતીં ધ્યાયે દુર્ગાં જયાખ્યાં ત્રિદશપરિવૃતાં સેવિતાં સિદ્ધિકામૈઃ. ઓમ ઋષિર્વાચ સકરાદયસુરગણા નિહતેતિ વીર્યે તસ્મિન દુરાત્મનિ સુરારિ બલે ચ દેવ્યા તાં તુષ્ટવો પ્રણતિ નમ્રશિરોધરાંસા વાગ્ભિઃ પ્રહર્ષ પુલકોદ્ગમ ચારુ દેહા દેવ્યા યયા તતમિદં જગદાત્મશક્ત્યા નિશેષ દેવગણ શક્તિ સમૂહ મૂર્ત્યા કામંબિકામખિલ દેવમહર્ષિ પૂજ્યા યસ્યા પ્રભાવમતુલં ભગવાનનંતો બ્રહ્માહરશ્ચ નહિ વક્તુમલં બલં ચ સા ચંડિકાખિલ જગત પરિપાલનાય નાસાય ચાશુભયસ્ય મતિં કરોતુ. યા શ્રી સ્વયં સુકૃતિનાં ભવને સ્વલક્ષ્મીઃ પાપાત્મનાં કૃતધિયાં હૃદયેષુ બુદ્ધિઃ શ્રદ્ધા શતાંકુલજના પ્રભવસ્ય લજ્જા તાં ત્વાન્નતાસ્મ પરિપાલય દેવી વિશ્વ. કિં વર્ણયામ તવ રૂપમચિંત્યમેતત્ કિં ચાતિ વીર્યમ સુરક્ષય કારી ભૂરિ કિં ચાહવે સુચરિતાનિ તવાદ્ભુતાનિ સર્વેષુ દૈવ્યસુ હૃદેવગણાદિકેષુ. હેતુ સમસ્ત જગતાં ત્રિગુણાપિ દોષૈર્નગ્નાયસિ હરિહરાદિભિરપ્યપાર સર્વાશ્રયાખિલમિદં જગદંશભૂત મવ્યા કૃતા હિ પરમા પ્રકૃતિ સ્વમાદ્યા. યસ્યા સમસ્ત સુરતા સમુદીરણેન તૃપ્તિં પ્રયાતિ સકલેષુ મખેષુ દેવી. સ્વાહા શિવૈ પિતૃગણસ્ય ચ તૃપ્તિહેતુ રુચાર્યસે ત્વમત એવ જનેષ્વધા ચ. યા મુક્તિહેતુરવિચિંત્ય મહાવ્રતા ત્વમભ્યસ્યસે સુનિયતેન્દ્રિય તત્ત્વસારૈઃ. મોક્ષાર્થિભિર્મુનિભિરસ્ત સમસ્ત દોષૈર્વિદ્યાશિષા ભગવતી પરમાહિ દેવી. શબ્દાત્મિકા સુયુમલજ્જુષાં નિધાન મુદ્ગીતરમ્ય પદ પાઠવતાં ચ સામ્નાં. દેવી ત્રયી ભગવતી ભવભાવનાય વાર્તા ચ સર્વજગતાં પરમાર્થિહંત્રી. મેધાસી દેવીદિતાખિલ શાસ્ત્રસારા દુર્ગાસી દુર્ગભવસાગર નૌરસંગા. શ્રી કૈટભારી હૃદયે કૃતાધિવાસા ગૌરી ત્વમેવ સસિ મૌલિ કૃત પ્રતિષ્ઠા. સત્સહસ્મમલં પરિપૂર્ણ ચંદ્ર બિંબાનુકારિ કનકોત્તમ કાંતિ કાંતમ. અત્યદ્ભુતમ પ્રણુતમાર્દરુષા તથાપિ વક્ત્રમ વિલોક્య સહસા મહિષાસુરેણ. દ્રષ્ટ્વા તુ દેવિ કુપિતમ ભ્રુકુટીકરાલ મુદ્યચ્ચ શંકસૃસચ્છવિયન્ન સદ્યઃ. પ્રાણાન મુમોચ મહિષસ્તદતીવ ચિત્રમ કેર્જીવ્યતે હિ કુપિતાંતકદર્શનેન. દેવિ પ્રસીદ પરમા ભવતી ભવાય સદ્યો વિનાશયસિ કોપવતિ કુલાનિ. વિજ્ઞાતમેતદધુનૈવ યદસ્તમેતાન નીતં બલં સુવિપુલં મહિષાસુરસ્ય. તે સંમતા જનપદે સુધનાનિ તેષાં ઈશાં વ્યસાંસિ ન ચ સીદધર્મવર્ગઃ. ધન્યાસ્ત એવ નિવૃતાત્મજ વૃત્યદારા યેષાં સદાભ્યુદયદા ભવતિ પ્રસન્ના. ધર્મ્યાણિ દેવિ સકલાનિ સદેવ કર્માણ ન્યત્યાદૃત પ્રતિદિનં સુકૃતિ કરોતિ. સ્વર્ગં પ્રયાચિ તતો ભવતિ પ્રસાદા લોકત્રયેપિ ફલદાનનુ દેવિ તેન. દુર્ગે સ્મૃતાર્ષિ ભીતિમશેષ જંતોઃ સ્વસ્તે સ્મૃતા મતિમતિવ શુભાં દદાશે. દારિદ્ર્ય દુઃખ ભયહારિણી કાત્વદમ્યા સર્વોપકાર કરણાય સદાર્દ્રચિત્તા. હે ભીર્હતે જગદુપેતિ સુખમ તથૈતિ
कुर्वन्तु नाम नरकाय चिराय पापम्। संग्राम मृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवे। दृष्ट्वैव किं न भवति प्रकरोति वस्म सर्वासुरा नरसि यत् प्रहिणोऽपि शस्त्रम्। लोकान् प्रयान्तु रिपवोऽपि सहस्रभूता इत्थं मतिर्भवति तेष्वपि नेति साध्वी। खड्गप्रभानिकर विस्फुरणैस्तथोग्रैः शूलाग्रकान्ति निवहेन दृशो सुराणाम्। यन्नागता विलयमासि मदिन्दुखण्ड योग्याननं तव विलोकयतां तदेता। दूर्वृत्तवृत्तशमनं तव देवि शीलम् रूपं तदेतद् विचिन्त्यमतुल्यमन्यैः। वीर्यञ्च हन्तृन तदेव पराक्रमाणा वैरिस्वपि प्रकटितैव दयात्वेधा। केनोपमा भवतु तस्य पराक्रमस्य रूपं शत्रुभयहार्यति हारि कुत्र। चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि। त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि ते पिहत्वा। नीता दिवं रिपुगणा भयमप्यपास्ता मस्माकमुन्वरसुरारि भवन् नमस्ते। शूलेन पाहि नो देवे पाहि खड्गेन चाम्बिके। घण्टास्वनेन पाहि चापद्याने स्वनेन च। प्राच्यां रक्षपतित्यां च चण्डिके रक्ष दक्षिणे। ब्राह्मणेनात्मशूलस्य उत्तरस्यां रथेश्वरी। सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते। यानि चात्यर्थघोराणि तैरक्षणात्मस्तरा भुवा। खड्गशूलगदादीनि यानि चास्त्राणि त्यम्बिके। करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः। ऋषेरुवाच एवं सुता सुरेर्दिव्यैः कुसुमैर्नन्दनोद्भवैः। अर्चिता जगदान्धात्री तथा गन्धानुलेपनैः। पत्या समस्ते दृतसैर्दिव्यैर्धूपेस्तु धूपिता। प्राह प्रसाद सुमुखे समस्तान् प्रणतान् सुरान् देव्युवाच। उरियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितम्। देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते। यदयं निहतः शत्रु रस्माकं महिषासुरः। यदि चापि वरो देयस्त्वयास्माकं महेश्वरे। संस्मृता संस्मृता त्वन्नो हिंसेथः परमापदः। यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलार्णे। तस्य वित्तादिविभवैर्धनधारादिसम्पदा। वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके। ऋषेरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः। तदेत्युक्त्वा भद्रकाले बभूर्वान्तर्हितानृपः। इत्येतत्कथितं भूप सम्भूता सा यथा पुरा। देवी देवा शरीरेभ्यो जगत्त्रयहितेषिणी। पुनश्च गौरीदेहात् सा समुद्भूता यथा भवत्। वधाय दुष्टदैत्यानां तथा शुम्भयोः। रक्षणाय च लोकानां देवानामुपकारिणे। तशृणुष्व मया ज्ञातम् यदावत् कथयामि दे। रें ॐ जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवि महात्म्ये सक्रादिस्तुतिनां चतुर्थः जगदम्बार्पणमस्तु।